समर्पयामि महागणाधिपतये नमः छत्र कामरादि सर्वोपचार पूजाः समर्पयामि यच्च पूज्या नामं ज्ञानव पूजा क्रिया विषयं नोनं सम्मोहन तव पूजा क्रिया विषयं नोनं सम्मोहन राजादि सत्यवं देवश्चलं मंत्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपादित पूजितं मया देवा परिपूर्ण तदस्तु ते मया देवा अनयाचारादि संकल्प विधानेन महागणाधिपति अर्चनेन भगवान भगवती सर्वात्महागण श्री जयतध्वनं महागणाधिपति बालदेवता सुप्रीता सुप्रसन्ना वरदा भवतु। उत्तरे शुभकर्मण्य विघ्नमस्तु भवन्तो प्रभवन्तु उत्तरे शुभकर्मण्य विघ्नमस्तु महागणाधिपति प्रसाद यजमानस्य शिरसा गृह्णामि सहस्रवरमा देवी शतमूला शतांकुरा सर्वतो हरदमे भावं दुर्वादुष्प प्रणाशनी महागणाधिपति अनुग्रह सिद्धिरस्तु गणपति क्लेष्टन कदलिक्षनितेन एकमेदन्त देवाहादानि वर्माणि प्रथमान्या सन्ते हरागम हिमानचले प्रपूर्वे साध्यासन्त देवाः महागणाधिपतये नमः यथास्थानं प्रवेशयामि स्वभरार्थे क्षेमादपुनरा गमनादजा नमस्कारं చేస్తూ చెప్పండి వక్రతుండ महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव मम सहकुटुम्बस्य सर्व कार्येषु सर्वदा महागणाधिपति मम अनुग्रह सिद्ध्यर्थं अनुज्ञां देहि महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी मम यथाशक्ति वीणा सरस्वती अधिकार योग्यता फल सिद्धि द्वारा यथाशक्ति विधानेन वसंत पंचमी पुण्यतिथि प्रातः काल अर्चनं पूजा करिष्ये अदुपुरट्ल तगनंడి महालक्ष्मी नमः महासरस्वती नमः అమ్మవారి దగ్గరికి కలశానికి అలానే అక్కడ మీ దగ్గర ఉన్న పుస్తకాలు ఉన్నాయి చూడండి సార్ మహాలక్ష్మి నమః మహాసరస్వతి నామాన్ని ఎడం చేతిలో అక్షరం కుడి చేతిలో అక్షరం ఓం విష్ణు ఓం శ్రీమాత్రే నమః బ్రాహ్మే నమః మాహేశ్వర్యే నమః కోమార్యే నమః వైష్ణవ్యే నమః వారాఖ్యే నమః माहेन्द्रिये नमः चामुण्डायै नमः महालक्ष्मी नमः केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्करषणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अशोकसदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः वेद्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमो नमः महासरस्वत्यै नमः नमो हिरण्यवाहवे नान्ये दिशान्यवतये नमः नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः नमः सस्पिञ्जराज श्रीमदेवतीनां पतये नमः नमो बभ्रशालविद्याधरेणां पतये नमः नमो भवस्ते हेतीलकदां पतये नमः नमो रुद्राजातदामिने क्षेत्राणां पतये नमः नमः सूताजाहञ्जाडवनानां पतये नमः नमो रोहिताजस्थापतये वृक्षाणां पतये नमः नमो मन्त्रदेवानिजाडिकक्षाणां पतये नमः नमो भवन्तदेवादिवत्सुताजौषधीनां पतये नमः नमो उच्चैर्घोषाजाकृतये देवत्रीणां पतये नमः नमः कृष्णगीताजधावते सत्वनां पतये नमः